श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री वेदपुरुषाय नमः। श्री शुक्लयजुर्वेदीय रुद्राष्टाध्यायी पाठः। अथ ध्यानम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् अस्तुतममरगणैर्व्याघ्रकृत्तिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। अथ प्रथमोऽध्यायः। हरिः ॐ मा गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधं मा गायत्री त्रिष्टुप् जगत्यानुष्टुप् सह बृहत्युष्णिहा ककुप्सोचिभिः शाम्यन्तु त्वा द्विपदाजाश्च तुखपदास्त्रिपदाजाश्च षट्पदाः विच्छन्दाजाश्च सछन्दाः सूचिभिः शाम्यन्तु त्वा सहस्तोमाः सह छन्दस आवृतः सह प्रमारिखयः सप्तदैव्याः पूर्वे खं पन्थमनुदृश्य धीरा अन्वालेभिरे रथ्यो नरस्मिन्ना जज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरङ्गमन्योतिकान्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। जेन कर्मण्यपसो मनीखिनो जज्ञे कृण्वन्ति विदथे खुधीराः जदपूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु जसमान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं मा जेन जज्ञस्तायते सप्ताहोता तन्मे मनः शिवसङ्कल्पमस्तु। जस्मिन् ऋचः सामजो गुङ्घे जस्मिन् प्रतिष्ठिता रथनाभाविवाराः जस्मिश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। सुखारथिरसवानिवजन्मनुख्यानेन्नीयतेभिः इव हृत्प्रतिष्ठं जदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ मा सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतस्पृत्वात्यतिष्ठद्दशाङ्गुलं मा पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं मा उतामृतत्वशेषानो जदन्येनातिरोहति एतावानस्य महिमातो ज्यायांश्च पुरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं देवी त्रिपादूर्ध्व उदयत्पुरुषः पादोऽसेहा भवत्पुनः ततो विख्वं व्यक्रामत्सासनानसने अभि। ततो विराडजायत विराजो अधिपूरुषः स जातो अत्यर्च्यत पश्चाद्भूमिमथो पुरः तस्माद्यज्ञः सर्वहुतः संहृतं पृखदाज्यं पशुंस्तांश्चक्रे वायव्यानारण्या ग्राम्याश्च जे तस्माद्यज्ञः सर्वहुतरिचः समानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद्यजुस्तस्मादजायत तस्मादस्वा अजायन्त जे के चोभयादतः गावो ह जज्ञिरे तस्माज्जाता अजावयः तं जज्ञं बर्हिः प्रौक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिखयश्च जे यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन्ना मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीद्बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यागुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शीर्ष्णोद्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रा तथा लोका अकल्पयन्ना यत्पुरुषेण हविखा देवा जज्ञमतन्वता वसन्तोऽस्यासीदाज्यं ग्रीक्ष्म इदमः शरद्धविः सप्तास्य सन्परिधयस्त्रिः सप्तसमिधः कृताः देवा जज्ञन्तन्वाना अबधनन् पुरुषं पशुं मां जज्ञेन जज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संहृतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमेति तन्वर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवनानि विश्वां जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन्ना यस्त्वैवं ब्राह्मणो विद्या तस्य देवा अशन्वसे श्रीश्च ते लक्ष्मीश्च पत्न्या वहोरात्रे पारश्वे नक्षत्राणि रूपमस्मिनौ व्यात्तं मां इष्णन्निखाणमुं मयि खाण सर्वलोकं मयि खाण। हरिः ॐ मा आशुः शिशानो वृषभो न भीमो घनाघनः क्षोभणश्च रखणीनां मा सङ्क्रन्दनो निमिख एकवीरः शतगुंसेना अजयत्साकमिन्द्रः सङ्क्रन्दनेन निमिखेन जिष्णुना जुत्कारेण दुष्यवनेन धृष्णुना तदिन्द्रेण जयत तत्थध्वं जुधो नर इखुहस्तेन वृष्णां स इखुहस्तैः सनिखङ्गिभिर्वसि सगुं सृष्टाशयुध इन्द्रो गणेन सगुं सृष्टजित्सोमपाबाहुसर्धुग्रधन्वा प्रतिहिताभिरस्ता। बृहस्पते परिधीया रथेन रक्षोहामित्रा अपबाधमानः प्रभञ्जन्सेनाः प्रमृणोजुधा जयन्नस्माकमेध्यविता रथानाम् बलविज्ञायस्थविरः प्रवीरः सहस्वान्वाजी सहमान उग्रः अभिवीरो अभिसत्वा सहोजा जैत्रमिन्द्ररथमातिष्ठ गोवित गोत्रभिदङ्गोविदं वज्रबाहुञ्जयन्तमजमप्रमृणन्तमोजसा इमगुंसजाता अनुवीरयध्वमिन्द्रगुंसखायो अनुसगुंरभध्वं माम् अभिगोत्राणि सहसा गाहमानोदयो वीरः शतमन्युरिन्द्रः दुष्यवनः पृतनाखाडयुध्योऽस्माकगुंसेना अवतु प्रयुत्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा जज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां मरुतो जन्त्वग्रं माम् इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुंसर्ध उग्रं मा महामनसां भुवनच्यवानाङ्घोखो देवानां जयतामुदस्थात् उदरेखयमघवन्नायुधान्युत्सत्त्वानां मामकानां मनागुंसि उदवृत्रहन्वाजिनां वाजिनान्युद्रथानां जयतां जन्तु घोखाः अस्माकमिन्द्रः समृते खुध्वजे क्वस्माकं जा इखवस्ता जयन्तु अस्माकं वीरा उतरे भवन्त्वस्मा उदेवा अवताह वेखु अमीखाञ्चितं प्रतिलोभयन्ति गृहाणाङ्गान्यप्येपरेहि अभिप्रेहि निर्दह हृत्सु शोकैरन्धेन मित्रास्तमसा सचन्तां मा अवशिष्टा परापतसरभ्ये ब्रह्मसगुंसिते गच्छामित्रान् प्रपद्य स्वमामीखाङ्कञ्चनोच्छिखः प्रेता जयता नर इन्द्रो वः शर्म गच्छतु उग्रावः सन्तु बाहवो नादृख्या यथा सथ असौ जासेनां मरुतः परेखामभ्यैति न ओजसा स्पर्धमाना ताङ्गुहत तमसा पवृतेन जथामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म गच्छतु विश्वाहा शर्म गच्छतु मर्माणि ते मर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्तां मा उरोर्वरीयो वरुणस्ते कृणोतु जयन्तं त्वानुदेवा मदन्तु। हरिः ॐ मा बिभ्राड्बृहत्पिबतु सौम्यं मध्वायुर्दधदज्ञपतावविहृतं मा वातजूतो जो अभिरक्षति त्मना प्रजाः पुपोखपुरुधा विराजति उदुत्यञ्जातवेदसन्देवं वहन्ति केतवः दृशे विश्वाय सूर्यं मा जेना पावकचक्षसा भुरण्यन्तञ्जना अनु त्वं वरुण पश्यसि दैव्यावध्वर्जु आगतगुं रथेन सूर्यत्वचा मध्वाजज्ञगुंसमञ्जाथे तं प्रज्ञथायं वेनश्चित्रं देवानां मां तं प्रज्ञथा पूर्वथा विश्वथे मथा ज्येष्ठता तिम्बरहिखदगुं स्वर्विदं मा प्रतीचीनं वृजनन्दोहसे धुनिमासुञ्जयन्तमनुया सुवर्धसे अयं वेनश्चोदयत्पृश्निगर्भा ज्योतिर्जरायो रजसो विमाने इममपागुं सङ्गमे सूर्यस्य शिशुन्न विप्रामतिभिरिहन्ति चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः। अप्राद्यावा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तस्थुखश्च आन इडाभिर्विदथे सुषस्ति विश्वानरः सविता देव एतु। अपि यथा जुवानो मत्सथा नो विश्वं जगदभिपित्वे मनीखा जदद्य कच्च वृत्रहन्नुदगा अभिसूर्य सर्वं तदिन्द्र ते वसे। तरणिर्विश्वदर्शतो ज्योतिकृदसि सूर्य विश्वमाभासि रोचनं मां तत्सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तोर्विततगुं संजभार जदेदयुक्तहरितः सधस्थादाद्रात्रिवासस्तनुते सीमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुते द्यौरूपस्थे। अनन्तमन्यदृशदस्य पाजः कृष्णमन्यध्वरितः संभरन्ति वणमहा असि सूर्यबलादित्यमहा असि महस्ते सतो महिमा पनस्यते धाद्देव महा असि वट्सूर्यस्रवसा महा असि सत्रादेव महा असि मन्ना देवानामसूर्यः पुरोहितो विभुज्योतिरदाभ्यं मां श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षत। वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिमा अद्या देवा उदिता सूर्यस्य निरगुं हसः विपरीता निरवध्यात। तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उत द्यौः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतां मर्त्यं च हिरण्ययेन सविता रथेन देवो जाति भुवनानि पश्यन्ना। हरिः ॐ मा ॐ भूर्भुवः स्वः। नमस्ते रुद्रमन्यव उतोत इखवे नमः। बाहुभ्यां मुतते नमः। जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकसीः। जामिखुं गिरिसन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसीः पुरुखं जगत। शिवेन वचसा त्वा गिरिसाक्षा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत। अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिखख अहिंस सर्वाञ्जं भयं सर्वाश्च जातु धान्यो धराचीः परासुव। असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः। ये चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखागुं हेड ईमहे। असौजो वसर्पतिनीलग्रीवो विलोहितः उतैनं गोपा अदृश्रन्नदृश्रन्नुदहार्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे। अथो जे अस्य सत्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोराज्ञोर्जां मां याश्च ते हस्त इखवः पराता भगवो वप। विजन्धनुः कपर्दिनो विशल्यो बाणवा उत अनिसन्नस्य जा इखव आभुरस्य निखङ्गधिः। जाते हेतिर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज। परिते धन्वनो हेतिरस्मान् ऋणक्तु विश्वतः। अथो ज इखुधिस्तवारे असमान्निधेहितं मा अवतत्यधनुष्ट्वगुं सहस्राक्षसते खुधे। निशीर्जशल्यानामुखा शिवो नः सुमना भव। नमस्त आयुधायानातताय धृष्णवे उभाभ्यां मुतते नमो बाहुभ्यां तव धन्वने। मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मा मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः। मानस्तोके तनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिखः। मानो वीरान् रुद्रभामिनो वधिर्हविखमन्तः सदमित्वा हवामहे। नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो। नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो। नमः सखपिञ्जराय तुखिमते पथीनां पतये नमो। नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो। नमो बभ्लुषाय व्याधिने नानां पतये नमो। नमो भवस्य हेत्यै जगतां पतये नमो। नमो रुद्राय ततायिने क्षेत्राणां पतये नमो। नमः सूताय हन्त्यै वनानां पतये नमो। नमो रोहिताय स्थपतये वृक्षाणां पतये नमो। नमो भुवन्तये वारिवस्कृतायौषधीनां पतये नमो। नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो। नम उच्चैर्घोषाय क्रन्दयते पतीनां पतये नमो। नमः कृत्स्नाय तया धावते सत्त्वानां पतये नमो। नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो। नमो निखङ्गिणे ककुभायस्तेनानां पतये नमो। नमो निचेरवे परिचरायारण्यानां पतये नमो। नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो। नमो निखङ्गिण इखुधिमते तस्कराणां पतये नमो। नमः श्रीकायेभ्यो जिघागुंसद्भ्यो मुष्णतां पतये नमो। नमो श्रीमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमः। नम उष्णीखिणे गिरिचराय कुलुञ्चानां पतये नमो। नम इखुमद्भ्यो धन्वायिभिशवो नमो। नम आतन्वानेभ्यः प्रतिदधानेभ्यशवो नमो। नम आयच्छद्भ्यो सद्भ्यशवो नमो। नमो विसृजद्भ्यो विद्यद्भ्यशवो नमो। नमः स्वपद्भ्यो जाग्रद्भ्यशवो नमो। नमः शयानेभ्य आसीनेभ्यशवो नमो। नमस्तिष्ठद्भ्यो धावद्भ्यशवो नमो। नमः सभाभ्यः सभापतिभ्यशवो नमो। नमो स्वेभ्यो स्वपतिभ्यशवो नमो। नम आव्याधिनीभ्यो विविध्यन्तीभ्यशवो नमो। नम उग्राभ्यस्त्रिगुंहतिभ्यशवो नमो। नमो गणेभ्यो गणपतिभ्यशवो नमो। नमो व्रातेभ्यो व्रातपतिभ्यशवो नमो। नमो गृत्सेभ्यो गृत्सपतिभ्यशवो नमो। नमो विरूपेभ्यो विश्वरूपेभ्यशवो नमो। नमः सेनाभ्यः सेनानिभ्यशवो नमो। नमो रथिभ्यो अरथेभ्यशवो नमो। नमः छत्रिभ्यः सङ्ग्रहीतृभ्यशवो नमो। नमो महद्भ्यो अर्भकेभ्यशवो नमः। नमस्तच्छभ्यो रथकारेभ्यशवो नमो। नमः कुलालेभ्यः कर्मारेभ्यशवो नमो। नमो निखादेभ्यः पुञ्जिष्ठेभ्यशवो नमो। नमः स्वनिभ्यो मृगयुभ्यशवो नमो। नमः स्वभ्यः स्वपतिभ्यशवो नमो। नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मेढुष्टमाय चेखुमते च। नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्गीयसे च नमो वृद्धाय च सवृधे च नमो ज्ञाय च प्रथमाय च नम आसवे चाजिराय च नमः शीघ्राय च सेभ्याय च नम ऊर्म्याय च वस्वन्याय च नमो नादेयाय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुध्न्याय च नमः शोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नम उर्वर्जाय च खल्याय च नमो वन्याय च कक्ष्याय च नमः स्रवाय च प्रतिसर्वाय च नम आसुखेणाय च सुरथाय च नमः सूराय च वभेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृशाय च नमो निखङ्गिणे चेकुधिमते च नमस्तीक्ष्णे खवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वेध्र्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय च वर्ख्याय च नमो वात्याय च रेख्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः सङ्गवे च पशुपतये च नम उग्राय च भीमाय च नमो ग्रेवधाय च दूरेवधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः सम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कूल्याय च नमः सख्याय च फेन्याय च नमः सिकत्याय च प्रवाहजाय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नम इरिण्याय च प्रपथ्याय च नमो व्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेहजाय च नमो हृदजाय च निवेक्याय च नमः काट्याय च गह्वरेष्ठाय च नमः सुख्याय च हरित्याय च नमः पागुंसव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नम ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णसदाय च नम उद्गुरमाणाय चाभिघ्नते च नम आखिदते च प्रखिदते च नम इकुकृद्भ्यो धनुकृद्भ्यश्च वो नमो नमो वः किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विचिनिवत्केभ्यो नमो विक्षिणत्केभ्यो नम आनिरहतेभ्यः द्रापे अन्धसस्पते दरिद्रनीललोहित आसां प्रजानामेकां पशूनां मा भेर्मारोङ्मोचनः किञ्चन ममता इमा रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिः यथा शमसद्विपदे चतुःपदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मा। जाते रुद्रशिवा तनुः शिवा विश्वाहा भेखजी शिवा ऋतस्य भेखजी तया नो मृडजीवसे परिनो रुद्रस्य हेतिर्वृणक्तु परितेखस्य दुर्मतिरघायोः अवस्थिरा मघवध्यस्तनुख्वमीध्वस्तोकायतनयाय मृड मेधुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृतिं वसा न आचर पिनाकं बिभ्रदा गहि विकिरिद्रविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुंहेतयो न्यमस्मन्निव वन्तु ताः सहस्राणि सहस्रशो बाहवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृधि असंख्याता सहस्राणि जय रुद्रा अधिभूम्यां मा ते खागुंसहस्रयोजने वधन्वानि तन्मसि अस्मिन्नहत्रणवे अन्तरिक्षे भवा अधि ते खागुंसहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठादिवगुं रुद्रा उपसृताः ते खागुंसहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाः सर्वा अधः क्षमाचराः ते खागुंसहस्रयोजने वधन्वानि तन्मसि जयवृक्षेखुसकपिञ्जरा नीलग्रीवा विलोहिताः ते खागुंसहस्रयोजने वधन्वानि तन्मसि जयभूतानामधिपतयो विशिखासः कपर्दिनः ते खागुंसहस्रयोजने वधन्वानि तन्मसि ये पथां पथिरक्षय ऐलवृदा आयुर्जुधः ते खागुंसहस्रयोजने वधन्वानि तन्मसि ये तीर्थानि प्रचरन्ति श्रीकाहस्तानि खङ्गिणः ते खागुंसहस्रयोजने वधन्वानि तन्मसि जैन्ये खुविविध्यन्ति पात्रे खुपिबतो जनान्न ते खागुंसहस्रयोजने वधन्वानि तन्मसि य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे ते खागुंसहस्रयोजने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जे दिविजेखां वर्खमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचिर्दशो दीर्चिर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्तिखमोजश्च नो द्वेष्टितमेखाञ्जम्भे दध्मः नमोऽस्तु रुद्रेभ्यो जेऽन्तरिक्षे जेखावात इखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचिर्दशो दीर्चिर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्तिखमोजश्च नो देष्टितमेखाञ्जम्भे दध्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जेखामन्नमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचिर्दशो दीर्चिर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्तिखमोजश्च नो देष्टितमेखाञ्जम्भे दध्मः। हरिः ॐ मा वयगुं सोमवृते तव मनस्तु नूखु बिभ्रतः प्रजावन्तः सचेमहि एखते रुद्रभागः सहस्रस्राम्बिकया तञ्जुखस्व स्वाहैखते रुद्रभाग आखुस्ते पशुः अवरुद्रमदीमहजवदेवन्त्र्यम्बकम् यथा नो वस्य संस्करद्यथा नः श्रेयसस्करद्यथा नो व्यवसाय यात भेखजमसि भेखजङ्गवे स्वाय पुरुखाय भेखजम्म सुखं मेखाय मेख्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनं उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः एतते रुद्रावसन्ते न परो मूजवतोतीः अवततधन्वा पिनाकावसः कृत्तिवासा अहिगुंसन्नः शिवोतीः। त्रायुखं जमदग्नेः कश्यपस्य त्रायुखं मा यद्देवेखु तन्नो अस्तु त्रयायुखं मा शिवो नामासि स्वधितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्यायुखेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय। हरिः ॐ मा उग्रश्च भीमश्च ध्वान्तश्च ध्वनिश्च सांस्वांश्चाभियुगवाच विक्षिपः स्वाहा। अग्निगुं हृदयेनासनिगुं हृदयाग्रेण पशुपतिं कृत्स्नहृदयेन भवं जग्ना सर्वं मतस्नाभ्यामीशानं वन्युना महादेवमन्तः परसव्येनो ग्रन्देवं वनिष्ठुना वसिष्ठहनुः सिंगिनिकोऽस्याभ्यां मा उग्रं लोहितेन मित्रगुं सौवृतेन रुद्रं दौर्व्रतेनेन्द्रं प्रक्रीडेन मरुतो बलेन साध्यान् प्रमुदा भवस्य कण्ठ्यगुं रुद्रस्यान्तः पार्श्वव्यं महादेवस्य जग्रच्छर्वस्य वनिष्ठुः पशुपतेः पुरीतत्। लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचे स्वाहा त्वचे स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मागुंसेभ्यः स्वाहा स्नावभ्यः स्वाहा स्तभ्यः स्वाहा मजभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजासाय स्वाहा व्यासाय स्वाहोद्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तपत्ये स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा घर्माय स्वाहा निकृत्यै स्वाहा प्रायश्चित्यै स्वाहा भेखजाय स्वाहा जमाय स्वाहा अन्तकाय स्वाहा मृत्यवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्यः गुं स्वाहा। हरिः ॐ मा वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसतिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे स्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे जज्ञेन कल्पन्तां मा प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चितं च म आधीतं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे जज्ञेन कल्पन्तां मा ओजश्च मे सहश्च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थीनि च मे परुगुंखि च मे शरीराणि च म आयुश्च मे जरा च मे जज्ञेन कल्पन्तां मा ज्येष्ठं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मेऽम्भश्च मे जयमा च मे महिमा च मे बरिमा च मे प्रतिमा च मे बर्खिमा च मे द्राघिमा च मे वृद्धं च मे वृद्धिश्च मे जज्ञेन कल्पन्तां मा सत्यं च मे श्रद्धा च मे जग च मे धनं च मे विश्वं च मे महश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिख्यमाणं च मे सूक्तं च मे सुकृतं च मे जज्ञेन कल्पन्तां मा ऋतं च मे मृतं च मे यक्ष्मं च मे नामय च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखाश्च मे सुदिनं च मे जज्ञेन कल्पन्तां मा जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संवि च मे जात्रं च मे सोश्च मे प्रसोश्च मे सीरं च मे लयश्च मे जज्ञेन कल्पन्तां मा सञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रविणं च मे भद्रं च मे श्रेयश्च मे वसीयश्च मे जसश्च मे जज्ञेन कल्पन्तां मा। ऊर्क च मे सोनृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सग्धिश्च मे सपीतिश्च मे क्रखिश्च मे वृष्टिश्च मे जैत्रं च म औद्भिद्यं च मे जश्नेन कल्पन्तां मां रयिश्च मे रायश्च मे पुष्टं च मे पुष्टि च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे कुयवं च मे चितं च मे नं च मे क्षु च मे जिष्णेन कल्पन्तां मां वितं च मे वेद्यं च मे भूतं च मे भविष्य च मे सुगं च मे सुपथ्यं च मरिधं च मरिधिश्च मे क्लिप्तं च मे क्लिप्तिश्च मे मतिश्च मे सुमतिश्च मे जश्नेन कल्पन्तां मा व्रीहयश्च मे जवाश्च मे माखाश्च मे तिलाश्च मे मुदगाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे णवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जश्नेन कल्पन्तां मा अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे श्यामं च मे लोहं च मे सीसं च मे त्रपु च मे जश्नेन कल्पन्तां मा अग्निशम आपश्च मे विरुधश्च म ओखधयश्च मे कृष्टपच्याश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे जश्नेन कल्पन्तां मा वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च म एम च म इत्या च मे गतिश्च मे जश्नेन कल्पन्तां मा अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे जश्नेन कल्पन्तां मा मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जश्नेन कल्पन्तां मा पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे जश्नेन कल्पन्तां मा अगुंसुश्च मे रश्मिश्च मे दाभ्यश्च मे अधिपतिश्च म उपागुंसुश्च मे अन्तर्जाम च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आस्वनिश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे जश्नेन कल्पन्तां मा आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मर्त्वतीयाश्च मे निकेवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पाग्निवतश्च मे हारियोजनश्च मे जश्नेन कल्पन्तां मा श्रुचश्च मे चमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे धिखवणे च मे पूतभ्रच म आधवनीयश्च मे वेदिश्च मे बर्हिश्च मे बभृथश्च मे स्वगाकारश्च मे जश्नेन कल्पन्तां मा गणिश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे द्यौश्च मेऽङ्गुलयः स्वकरयो दिशश्च मे जश्नेन कल्पन्तां मा मृतं च म ऋतवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे ऊर्वशी वे बृहद्रथन्तरे च मे जश्नेन कल्पन्तां मा एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिः च मे त्रयोविंशतिः च मे पञ्चविंशतिः च मे सप्तविंशतिः च मे नवविंशतिः च म एकत्रिंश च मे त्रयस्त्रिंश च मे जश्नेन कल्पन्तां मां चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिः च मे चतुर्विंशतिः च मे अष्टाविंशतिः च मे द्वात्रिंश च मे षट्त्रिंश च मे चत्वारिंश च मे चतुश्चत्वारिंश च मे अष्टाचत्वारिंश च मे जश्नेन कल्पन्तां मा। त्रयविश्च मे त्रयवी च मे द्वितीयवाट् च मे द्वितीयो हि च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्जवाट् च मे तुर्जो हि च मे जिष्णेन कल्पन्तां मां पष्ठवाट् च मे पष्ठौ हि च म उषा च मे वसाश्च म ऋखभश्च मे मेह च मे नटमाश्च मे धेनुश्च मे जिष्णेन कल्पन्तां मा वाजाय स्वाहा प्रसवाय स्वाहा पिजाय स्वाहा कृतवे स्वाहा वसवे स्वाहा हर्पतये स्वाहा हेन मुग्धाय स्वाहा मुग्धाय वैनगुंसिनाय स्वाहा विनगुंसिन आन्त्यायनाय स्वाहा अन्त्याय भुवनाय स्वाहा भुवनस्य पतये स्वाहा अधिपतये स्वाहा प्रजापतये स्वाहा यन्ते राणमित्राय जन्तासि जमन ऊर्जे त्वा वृष्टे त्वां प्रजानां त्वाधिपत्याय आयुर्जज्ञेन कल्पन्तां प्राणो जज्ञेन कल्पन्तां चक्षुर्जज्ञेन कल्पतां श्रोत्रं जज्ञेन कल्पतां वाग्जज्ञेन कल्पतां मनो जज्ञेन कल्पतां आत्मा जज्ञेन कल्पन्तां ब्रह्मा जज्ञेन कल्पतां ज्योतिर्जज्ञेन कल्पतां स्वर्जज्ञेन कल्पन्तां पृष्ठं जज्ञेन कल्पतां जज्ञो जज्ञेन कल्पतां मा स्तोमश्च जजुश्च ऋक्च साम च बृहच्च रथन्तरञ्च स्वर्देवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूमवेट् स्वाहा। हरिः ॐ मा ऋचं वाचं प्रपदे मनो जजुः प्रपदे शाम प्राणं प्रपदे चक्षुः श्रोत्रं प्रपदे वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुषो हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः। कया नश्चित्र आभुवदूति सदा वृधः सखा कया सचिष्टया वृता कस्त्वा सत्यो मदानामगुंहिष्टो मत्सदन्दसः दृढाचिदारुजे वसु अभिखुणः सखीनामविता जरित्रीणां मा सतं भवास्यूतिभिः कया त्वन्न ऊत्यामि प्रमन्दसे बृहन्ना कया स्तोतृभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुःपदे सन्नो मित्रः संवरुणः सन्नो भवत्वर्जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतागुं सन्नस्तपतु सूर्यः सन्नः कनिकदद्देवः पर्जन्यो अभिवर्खतु अहानि सम्भवन्तु नः सगुं रात्रिः प्रतिधीयतां मां सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रा वरुणा रातहव्या सन्न इन्द्रा पूखणा वाजसातौ समिन्द्रा सोमा सुविताय संजोः सन्नो देवीरभिष्टय आपो भवन्तु पीतये संजोरभिस्रवन्तु नः स्योना पृथिविनो भवान् ऋक्षरा निवेशनी जच्छानः सर्मसप्रथाः आपो हिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे जो वः शिवतमो रसस्तस्य भाजयते हनः उसतीरिव मातरः तस्मा अरङ्गमामवो जस्य छयाय जिन्वथ आपो जनयथा च नः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते द्रिगुंहमामित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्तां मां मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे धृते द्रिगुंहमा योक्ते सन्द्रसि जिव्या संयोक्ते सन्द्रसि जिव्या सम्मा नमस्ते हरसे शोचिखे नमस्ते अस्त्वर्चिखे अन्यास्ते अस्मत्तपन्तु हेतयः पावको असमभ्यगुं शिवो भव। नमस्ते अस्तु विद्युते नमस्ते स्नैत्नवे नमस्ते भगवन्नस्तु जतः स्वः समीहसे जतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः। सुमित्रिया न आप ओषधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जोऽस्मान् द्वेष्टिरञ्च वयं दुःखमः। तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश्च शरदः शतात। हरिः ओं मा स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। पयः पृथिव्यां पय ओषधीषु पयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु महजम्मा। विष्णोरराटमसि विष्णोः स्नत्रेस्थो विष्णोः शिवरसि विष्णोर्ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा। अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता। ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे नाति भवे भवस्व मां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः। श्रेष्ठाय नमो रुद्राय नमः। कालाय नमः। कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः। सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणो अधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो मा। शिवो नामासि स्वदितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः। निवर्तयाम्यायुघेनाद्याय प्रजननाय रायस्वोघाय सुप्रजास्त्वाय सुवीर्याय विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रन्तन्न आसुव। औः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। ॐ सर्वेषां वा एकवेदानागुं रसो यत्साम सर्वेषामेवैनमेतद्वेदानागुं रसेनाभिखिञ्चति। ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु। अनेन कृतेन श्रीरुद्राभिषेककर्मणा श्रीभवानी शङ्कर महारुद्रः प्रीयतां न मम। ॐ श्री शाम्ब सदाशिवार्पणमस्तु। प्रिय मित्रों, इस पाठ के द्वारा आप संपूर्ण रुद्री का पाठ कर सकती हैं, शुद्ध तरीके से पाठ भी तैयार कर सकती हैं। आप इसी प्रकार के वीडियो देखने के लिए चैनल को ज़्यादा से ज़्यादा सब्सक्राइब करें एवं आगामी वीडियो की सूचना पाने के लिए बेल आइकन के बटन को अवश्य दबाएं, जिससे आगामी वीडियो की सूचना आपको मिल सके। मिलते हैं अगले वीडियो में। हर हर महादेव।